पूर्णाहुते उत्तमां जुहोति पूर्णाहुतिम् उत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इमं वै पूर्णाहुतिः अस्यमेव प्रतिष्ठते। ॐ सप्तास्यासन् परिदयः त्रिसप्तसमितः कृताः देवाय यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साध्या ऋषयश्च ये स्वाहा। हरिद्रारञ्जिते देवि सुखसौभाग्यदायिनी हरिद्रान्ते प्रदास्यामि गृहाण त्रिपुराम्बिके। कुङ्कुमं कान्तिदं दिव्यं सर्वकामफलप्रदं सर्वदेवेश्च सम्पूज्य गृहाण वरदा भव स्वाहा। ॐ गन्धद्वारानुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां त्वामिहोपह्वये श्रियम् मनसः काममाकूतिं द्वाचः सत्यमशीमहे नाम रूपमन्यस्य मयि श्रेयताम्यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिग्धानि चिक्लीतवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले।